श्रीकृष्णपरब्रह्मणे नमः श्रीकृष्णः श्री रुक्मिणीनाथो वसुदेवप्रियात्मजः देवकीगर्भसञ्जातो यशोदानन्दवर्धनः बलभद्रप्रियो देवः नन्दव्रजनार्चितः गोगोपगोपिकानाथो वृन्दावनान्तसञ्चरः बर्हिः पिञ्छावचूडाङ्गो पूतनागर्ववारकः शकटासुरसंहर्ता धेनुकासुरभञ्जनः गोगोपगोपिकालोलः वेणुनादविशारदः गोवर्धनाचलोद्धर्ता इन्द्रादिदेवपूजितः बर्हिः पिञ्छावचूडाङ्गो पूतनागर्ववारकः शकटासुरसंहर्ता धेनुकासुरभञ्जनः गोगोपगोपिकालोलः वेणुनादविशारदः गोवर्धनाचलोद्धर्ता इन्द्रादिदेवपूजितः यमुनावेगसंहारी वेगसंहारी कालीयसर्पमर्दनः कंस चानोरसंहर्ता शिशुपालगर्वभञ्जनः सत्यभामासमायुक्तो नरकार्णवतारकः जाम्बवती समोपेतो जाम्बवन्तप्रपूजितः विजयहृदयाधीशो गीताशास्त्रप्रबोधकः जगदे शम्भुः जीवलोकगुरुर्गुरुः अक्रोरोद्धवसंस्तुत्यः द्रौपदीमानरक्षकः कुब्जकृष्टाम्बरानन्दी मुचिकुन्दप्रसादकः द्वारकानगराधीशः मधुरापुरपालकः हस्तिनापुरसञ्चारी वृन्दावनसंसेवितः